साधो सहस्रसे रेखा पुरुषः ओम धान महित्योः पृथिवी चनायिम जजन्मिकतामापिभृतान् हरिमभिः धान्यमसि धेनुः देवान् प्राणायतो दानायत्वा ध्यानायत्वा दीर्घामनुपस्थितिमा युखे तान् देवो वः सविता हिरण्यपाणिः प्रतिगृह्णातु चन्द्रेण पाणिना चक्षुषे त्वा महीनां पयोसि आजिघ्रकलशं अजात्वा विसन्तिन्दवः पुनरूर्जां निवर्तु सुसानः सहस्रमुखोधारापयस्वति पुनर्मापिसकाद्रैः वरुणसोकं वनमसि वरुणसस्तम्भसचनीस्त वरुणचरितसदन्यसि वरुणचरितसदनमसि वरुणचरितसदनमासीत सर्वोपकारार्थे गन्धागतपुष्पाणि समर्पयामि। ॐ नमोऽस्तु सर्वेभ्यो जय केश पृथिवी मनो जय अंतरिक्षे जय दिवितेभ्यः सर्वेभ्यो नमः। नागराजाय नमः। सर्वोपकारार्थे गन्धागतपुष्पाणि समर्पयामि। ओम भद्रान अग्निराहुत भद्रारातिः सुभगभद्र अध्वरः भद्राहुत प्रशस्तयः। ओम नंदाय नमः, भद्राय नमः, जयाय नमः, रिक्ताय नमः, पूर्णाय नमः। सर्वोपचारार्थे गन्धागतपुष्पाणि समर्पयामि। ओम जतो यतः समीहसे ततो न अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः। मंत्रपुष्पांजलिं समर्पयामि। ओम नमो देव्ये महादेव्ये शिवाय सत्यं नमः। नमः प्रकृते भद्राय नियतः प्रणतास्पदां रौद्राय नमो नित्याय गौर्ये धात्रे नमो नमः। ज्योतिष्णाय ज्ञानरूपिणे सुखाय सत्यं नमः। कल्याणे प्रणतां वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये भूभृतां लक्ष्मे सर्वाण्यते नमो नमः। दुर्गाय दुर्गपालाय साराय सर्वकारिण्ये ख्याते तथा कृष्णाय धूम्राय सततं नमः। अति सौम्याय रौद्राय रतास्तस्यै नमो नमः। नमो जगत् प्रतिष्ठाय देव्यै कृते नमो नमः। नमो ॐ गंगादिनदीभ्यो नमः। गंगादेव्यै नमः। मंत्रपुष्पांजलिं समर्पयामि। विश्वकर्मणे नमः। सर्वोपकारार्थे गन्धागतपुष्पाणि समर्पयामि।